कनिष्ठाय च नमः, पूर्वजाय च परजाय च नमो, मध्यमाय च वृद्धाय च नमो, जग्न्याय च पुण्याय च नमः, शोभ्याय च प्रतिसर्जाय च नमो, जाम्याय च क्षेम्याय च नमः, श्लोक्याय च वसन्याय च नमः, घोरवर्जाय च कल्याय च नमो, पर्याय च कर्याय च नमः, श्रवाय च प्रतिश्रवाय च नमः, सुखेणाय च सुरथाय च नमः, सूराय च भवीर्धिने च नमो, भीर्भिने च कवचिने च नमो, परमिणे च वरुधिने च नमः, सुरताय च सुच्छेनाय च नमो, दुन्दुभ्याय च अनन्याय च नमो, धिषवे च प्रविशाय च नमो, निगङ्गीणे च कुधिमते च नमस्तिक्षणे कविचायुधिने च नमः, स्वायुधाय च सुधन्वने च नमः, कात्याय च नित्याय च नमः, कुल्याय च सरस्याय च नमो, नादेयाय च वैशन्ताय च नमः, गोप्याय च पात्याय च नमो, विद्याय च नाव्याय च नमो, मेघ्याय च विद्युत्याय च नमो, वाक्याय च वाक्याय च नमो, वास्तव्याय च वादेग्म्याय च नमो, वास्तव्याय च वास्तुवाय च नमः, सोमाय च रुद्राय च नमः, ताम्राय च आरुणाय च नमः, शङ्गवे च पशुपतये च नमः, उग्राय च भीमाय च नमो, ग्रेवधाय च दुरेवधाय च नमो, हन्त्रे च हनीयसे च नमो, वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः, शम्भवाय च मयोभवाय च नमः, शङ्कराय च मस्कराय च नमः, शिवाय च वार्जाय च नमः, शिवाय च शिवतराय च नमः, वार्जाय च वार्जाय च नमः, वरप्रतरणाय चोतरणाय च नमः, तीर्थ्याय च कुल्याय च नमः, सख्याय च केन्द्र्याय च नमः, शिखर्याय च प्रवाचाय च नमः, एकों शिक्षणाय च नमः, कवर्धने च पुनस्तये च नमः, एड्याय च प्रभुत्याय च नमः, व्रजाय च गोष्ठाय च नमः, स्त्रत्याय च गृहजाय च नमः, हृदयाय च निवेक्याय च नमः, कात्याय च गौवरिष्ठाय च नमः, सुख्याय च हरित्याय च नमः, पाकं शव्याय च रस्याय च नमो, लोभ्याय च लोभ्याय च नमः, उर्व्याय च सुर्व्याय च नमः, पर्णाय च पर्णसदाय च नमः, गुरुमाराय च अभिगणते च नमः, आखिदते च प्रखिदते, गोकर्भ्यो धनुष्कृतभ्यो नमो नमः, वहगिरिकेभ्यो देवानागो हृदयेभ्यो नमो, विष्णुवकेभ्यो नमो, विष्णुवकेभ्यो नमः, आनिर्हतेभ्यः ग्रामे अन्धसपते दरिद्रनीललोहित आशां प्रजानां मेघां पशूनां माभिर्मारुङ्गभीषणः किञ्चनामोदयिमारुदाय दवशेक।